आनंदमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे श्रीलक्ष्मीवल्लभारम्भां विखनो मुनिमध्यमां स्वराचार्यपर्यन्तां वन्दे गुरुपरम्पराम् ओं भूः ओं भुवः ओं स्वाहा ओं महः ओं जनः ओं तपः ओं सत्यों तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्सुवरं शुभाभ्यां शुभे शोभनाभ्युदये मुहूर्ते श्रीमहाविष्णुनाट्या प्रवर्तमानस्याद्य ब्रह्मणः श्वेतवराहकल्पे वैवस्वरमन्त्रे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखंडे मेरोर दक्षिणदिग्भागे श्रीवेंकटाचलस्योत्तरदिग्भागे श्रीअहोबलगरुडाचलस्य पूर्वदिग्भागे श्रीरंगास्योत्तरदेशे कृष्णाकावेर्योर्मध्यदेशे भगवदालये भगवद्भागवताचार्यचरणसन्निधौ अस्मिन् वर्तमानेन व्यावहारिकचान्द्रमानेन प्रभवादिषट्चरं मध्ये स्वस्ति श्री विश्वावसनाम संवत्सरे दक्षिणाजने हेमवन्त ऋतौ पौष्यमासे शुक्लपक्षे चतुर्थ्यां वासरः वासरस्तु सौम्यवासरयुक्तायां शुभनक्षत्रशुभयोगशुभकर्णे यौवनविशेषणविशिष्टायां स्यां शुभतिथौ वत्सदेव देवस्य भगवतो नारायणस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीपुरुषोत्तमस्य एतदु श्रीगिरिक्षेत्रवासिनः श्रीभुनीलासमेर श्री श्रीनिवासस्वामिनः प्रीत्यर्थं श्रीमान् हिरमानस्य त्रयसुगोत्रोद्भवस्य झान्सीराणीनाम्न्याः सह कुटुम्बस्य त्रयसुगोत्रोद्भवस्य वेङ्कटसुशीलादेवीनाम्न्याः सह कुटुम्बस्य त्रयसुगोत्रोद्भवस्य लक्ष्मीकुमारीनाम्न्याः सह कुटुम्बस्य गौतमसगोत्रोद्भवस्य वेङ्कटरामकृष्णरावनामधेयस्य धर्मपत्नी इन्दिरादेवीनाम्न्याः सह कुटुम्बस्य त्रयसुगोत्रोद्भवस्य वेङ्कटेश्वररावनामधेयस्य सह कुटुम्बस्य त्रयसुगोत्रोद्भवस्य श्रीनिवासचरणराजीवनामधेयस्य धर्मपत्नी श्रीलतानाम्न्याः सह कुटुम्बस्य त्रयसुगोत्रोद्भवस्य जयशङ्करशर्मानामधेयस्य धर्मपत्नी कमलादेवीनाम्न्याः सह कुटुम्बस्य त्रयसुगोत्रोद्भवस्य फणिकुमारशर्मनामधेयस्य धर्मपत्नी मधुशालिनीनाम्न्याः सह कुटुम्बस्य त्रयसुगोत्रोद्भवस्य राजलक्ष्मीनाम्न्याः सह कुटुम्बस्य त्रयसुगोत्रोद्भवस्य कुमारात्रेयनामधेयस्य धर्मपत्नी सुब्बहिमबिन्दूनाम्न्याः सह कुटुम्बस्य पराशरगोत्रोद्भवस्य कृष्णकिशोरनामधेयस्य धर्मपत्नी रम्यप्रणीतानाम्न्याः सह कुटुम्बस्य भारद्वाजसुगोत्रोद्भवस्य श्रीकरनामधेयस्य धर्मपत्नी मानसानाम्न्याः सह कुटुम्बस्य भारद्वाजसुगोत्रोद्भवस्य श्रीरामनामधेयस्य धर्मपत्नी अनुराधानाम्न्याः सह कुटुम्बस्य काश्यपसुगोत्रोद्भवस्य मायालक्ष्मीनाम्न्याः सह कुटुम्बस्य काश्यपसुगोत्रोद्भवस्य शिवप्रसादनामधेयस्य धर्मपत्नी श्रीवल्लीनाम्न्याः सह कुटुम्बस्य अय्यवालगोत्रोद्भवस्य वेङ्कटरमेशनामधेयस्य धर्मपत्नी श्रीदेवीनाम्न्याः सह कुटुम्बस्य वसिष्ठगोत्रोद्भवस्य शरच्चन्द्रनामधेयस्य धर्मपत्नी निहितानाम्न्याः सह कुटुम्बस्य वल्लट्लगोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य धर्मपत्नी सुब्रह्मण्येश्वरीनाम्न्याः सह कुटुम्बस्य कुलकुलगोत्रोद्भवस्य पट्टाभिरामधेयस्य धर्मपत्नी पद्मानाम्न्याः सह कुटुम्बस्य विष्णुगोत्रोद्भवस्य अरुणप्रकाशनामधेयस्य धर्मपत्नी सुनीतानाम्न्याः सह कुटुम्बस्य पुष्पालगोत्रोद्भवस्य आदिशिववरप्रसादनामधेयस्य धर्मपत्नी सत्यवाणीनाम्न्याः सह कुटुम्बस्य नवनन्दलगोत्रोद्भवस्य अञ्जनाप्रियानाम्न्याः सह कुटुम्बस्य विष्णुगोत्रोद्भवस्य ललितम्मानाम्न्याः सह कुटुम्बस्य वसुमनेळ्लगोत्रोद्भवस्य मालकोण्डय्यनामधेयस्य धर्मपत्नी अञ्जम्मानाम्न्याः सह कुटुम्बस्य पमिडिपल्लगोत्रोद्भवस्य निरञ्जनकुमारनामधेयस्य धर्मपत्नी वेङ्कटदुर्गानाम्न्याः सह कुटुम्बस्य पुनगशलगोत्रोद्भवस्य उषाराणीनाम्न्याः सह कुटुम्बस्य श्रीशैलगोत्रोद्भवस्य शारदानाम्न्याः सह कुटुम्बस्य सबान्धवस्य सुपरिवारस्य क्षेमस्थैर्यधैर्यवीर्यविजयाभयाैरारोग्य ऐश्वर्याभिवृद्ध्यर्थं मे ततो श्रीगिरिक्षेत्रवासिनः श्रीभुनीलासमेत श्री श्रीनिवासस्वामिनः ऋतुबालारविन्दे गोक्षेत्रे गोपूजां करिष्ये।